संसार नाट्य निर्माणे यावकाश विधानतः पूर्वरंगायते व्योम मूर्तिं तां शांकरीं नुमः। विश्वबीज प्ररोहार्थं मूलाधार तया स्थितम् धर्तृशक्तिमयं वन्दे धरणीरूपमीश्वरम्। सम्मान्याः वेदांत विद्या विशारदाः संस्कृत विभागाध्यक्षाः श्रीमत्यः शैला महाभागाः, सम्मान्याः अस्य कार्यक्रमस्य उत्सव मूर्तयः शोभा महाभागाः, धीमत्यः विदुष्यः विजयकुमार्यः अथवा उभौ दंपती उन्नीकृष्णन् महाभागः, देशस्य नानादिग्भागेभ्यः समुपस्थिताः ज्येष्ठाः वरिष्ठाः कनिष्ठाः विद्वत्तल्लजाः विद्वन्मण्डनायमानाः वर्खेडी महोदयाः, यैः अत्यन्तं रमणीयतया प्रकृतविषयस्य स्थापना स्वकीये उद्घाटनभाषणे विहिता। सर्वान् भवतः नमामि। भवद्भ्यः सर्वेभ्यो नमः। छात्राः अपि बहुसंख्यकाः अत्र सन्तीति महान् परितोषः। कनिष्ठाः अपि विद्वांसः नाना दिग्भागेभ्यः अत्र योजितवन्तः सन्ति। तान् सर्वान् सुभाषिषा वर्धापयामि। अत्यन्तम् उपादेयः अवसरोचितश्च विषयः अस्याः संगोष्ठ्याः कृते विमर्शाय उपात्तः इति आयोजकान् अपि अभिनन्दामि। कृतज्ञतां च ज्ञापयामि। विदुषां वचनामृतपानस्य महान् लाभः मया प्राप्तश्च। नाट्यशास्त्रस्य विषये एतत्तु वयं जानीमः एव यत् प्रायशः द्वाभ्यः सहस्रादिभ्यः from more than 2 millennia Natyashastra has continued to be a perennial source for all Indian art traditions, especially theatre traditions. आकर ग्रंथोऽयं कश्चन वर्तते। यथा महाभारतं समग्रायाः भारतीय संस्कृतेः आकरभूतः ग्रन्थः कश्चन वर्तते। धर्मे चार्थे च कामे च मोक्षे च भरतर्षभ यदि हास्ति तदन्यत्र यन्ने हास्ति न तत्क्वचित्। तथैव कलासु शिल्पकलासु नृत्यकलायां नाट्यकलायां वा सौन्दर्यशास्त्रे वा यत् किञ्चनपि भारते वर्तते तत्सर्वं नाट्यशास्त्रे वर्तते इति ध्रुवो मम विश्वासः। यथा भारतीय परंपरायाः संस्कृतेश्च स्रोतोरूपेण व्यासमुनिः राराजते तथैव समग्रायाः अस्माकं कलापरंपरायाः स्रोतः पुरुषरूपेण भरतमुनिः राराजते इत्यपि वयं वक्तुं शक्नुमः। तत्र नाट्यशास्त्रस्य इदं वैशिष्ट्यं यथा वर्खेडी महोदयैरपि उक्तं यत् किञ्चित् स्वातन्त्र्यं तत्र वर्तते। स्वातन्त्र्याय अवकाशः तत्र भरतमुनिः प्रायशः स्वकीयेषु सिद्धान्तेषु प्रददात्येव। He makes room for a kind of scope of interplay between regional theatre traditions, between diverse theatre traditions. इति नाट्यशास्त्रस्य कश्चन सैद्धान्तिकी या वर्तते रूपरेखा, the framework of theories which is there in the Natyashastra. There itself there is a scope for an interplay, exchange between diverse theatric traditions. तत्र उदाहरणानि अत्र दातुम् अवकाशः नास्ति। महान् अयं विषयः वर्तते। तत्र त्रयः पक्षाः सम्भवन्ति। यतोहि तत्र कालस्य सीमा नैव निर्धारितः आयोजकैः। कस्मिन् काले नाट्यशास्त्रेण भारतीय रंगमञ्चानां भारतीय नाट्यपरम्पराणां वा सम्बन्धः विचारपदवीं नेयः इति तैः नैव निर्धारितम्। अतएव प्राचीनकाले आवेदिककालात् ततोपि प्राचीनकालात् एव
नाट्यशास्त्रस्य कः सम्बन्धः भारतीय रङ्गपरम्परया नाट्यपरम्परया वा अभूत् इति एकः पक्षः कालदृशा सम्भवति। अनन्तरं च ऐतिहासिके काले मध्यकाले वा मध्ययुगे वा मेडिवल पीरियड इति संज्ञप्ते। कः सम्बन्धः भरतमुनेः नाट्यशास्त्रग्रन्थस्य भारतीय नाट्य परम्पराभिः ये नाना नाट्यरूपाणि यानि यानि विकसन्ति स्म तैः सह कः सम्बन्धः भरतमुनेः नाट्यपरम्परायाः नाट्यशास्त्रग्रन्थस्य वा विलसति स्म इति अपरः पक्षः। अनन्तरं च प्री मॉडर्न काले ततोऽनन्तरं च आधुनिके काले नाट्यशास्त्रस्य कः सम्बन्धः भारतीय नाट्यप्रस्थानैः नाना नाट्यप्रस्थानैः सह वर्तते इति महान् विषयः अयं वर्तते। न केवलं कालदृष्ट्या अपि तु विषयस्य यत् स्वरूपं वर्तते तत्र कीदृशं नाट्यं केन दृशा नाट्यशास्त्रेण सम्बद्धम्। संस्कृतनाट्यं यद् वर्तते यत् प्रस्थानं भरतमुनिना निरूपितं तेन यद् रङ्गमञ्चः विकासं प्राप तस्य सम्बन्धः विचार्येत, अथवा लोके यानि नाना नाट्यरूपाणि विकसन्ति स्म तैः सम्बन्धः विचार्येत, अथवा यत् आधुनिकं नाट्यं वर्तते मॉडर्न थिएटर वर्तते तेन कश्चन सम्बन्धो वर्तते वा न वा नाट्यशास्त्रस्य इत्यपि विचार्येत इति नाना विकल्पाः विचारपदवीम् अधिरोहन्ति। Whether we are to discuss here about the interrelationship between Natya Shastra and the ancient Indian theater forms, or relationship between Natya Shastra and theaters of medieval period, or relationship between Natya Shastra and modern theaters. अत्र इति व्यापकता कश्चन वर्तते। अहं सर्वान् एव पक्षान् किञ्चित् संकलय्य संक्षेपेण वच्मि, अन्यथा भूयान् विस्तारः स्यात्। प्राचीन काले वयं पश्यामः यत् कश्चन नाट्यविशेषाः कश्चन व्यवहारे आसन्नेव। नाट्यशास्त्रं यदा प्रणीतं संकलितं वा संकलितं स्यात् ईसातः 2 शतकयोः पूर्वं वा 2nd सेञ्चुरी BC मध्ये प्रकृतं रूपं नाट्यशास्त्रस्य संहितारूपेण समागतं वा ततोपि प्राचीना परंपरा नाट्यशास्त्रस्य वर्तते इति तु स्पष्टमेव। किन्तु यापि कापि नाट्यशास्त्रस्य परंपरा ततोपि प्राचीनतरा परंपरा वर्तते नाट्यव्यवहारस्य। थिएटर हैज ऑलवेज बीन इन प्रैक्टिस। थिएटर हैज बीन विद अस द डे when Homo sapiens came on the earth. किंचित नाट्य रूपम तो मानव जातो भवत्येव। नाट्यं तो विलसति, अनन्तरं शास्त्रं निर्मीयते, तो लक्ष्यानुसारेण लक्षण ग्रंथाः प्रणीयन्ते। लक्षणानुसारेण तो लक्षणस्य विकासः न भवति। परस्तात् ये व्यवहाराः भवन्ति तेषां नियमनं, तेषां शास्त्रेण तत्र मार्गदर्शनम् अवश्यं भवेत्। किन्तु प्राचीनं किंचित् नाट्यमासीत्, तस्य नाट्यस्य किं स्वरूपं? वेदेष्वेव वयं तत्र स्वरूपं पश्यामः। यद् ये वैदिकयज्ञाः सन्ति तेषु नाट्यं विलसति। अत्र बहु वक्तव्यं शक्यते। भरतमुनिरेव कथयति यत् जग्रापाठ्यं ऋग्वेदात् समभ्यो गीतिमेव च यजुर्वेदाद् अभिनयान् रसान् अथर्वणादपि। अभिनवगुप्तस्य विस्तरेण व्याख्याति यत् कथं यजुर्वेदादेव अभिनयाः आगताः। यतो यज्ञे प्रदक्षिणादिकं यद् भवति, हस्तसञ्चालनं यद् भवति, तत् सर्वं तत्र नाट्यरूपं, तत्र प्रिजंशन् भवति। अत्र इमे देवाः आहूताः सन्ति, अत्र अस्माभिः पदास्पर्शः न कार्यः इति मन्त्रपाठे एतत् प्रिजंशन् भवति। इयं तु नाट्यकल्पना भवति। सर्वं नाट्यं तत्र विजृम्भते यज्ञस्य सम्पादने, किन्तु नाट्यान्यपि तत्र अनुष्ठीयन्ते। ब्रह्मचारी पुंशली संवादः तत्र सोमयागविधौ यः वर्णितः कात्यायनश्रौतसूत्रे लाट्यायनश्रौतसूत्रे च, अनन्तरं च अध्वर्यु सोमविक्रयी संवादः, तत्तु प्रहसनात्मकः संवादः सर्वः वर्तते। नाट्यं तत्र विलसति। एतानि नाट्यानि तत्र वैदिककाले अत्यन्तं प्राचीनकाले प्रचलन्ति। अनन्तरं च सुपर्णाध्यायः इति किञ्चित् नाट्यं समुपलब्धम्। वैदेशिकैः विद्वद्भिः महता परिश्रमेण सम्पादनं कृत्वा तत्र प्रकाशितं, भारतेषु उपलब्धं नासीत्। वैदिक भाषायां विरचितं नाट्यं वर्तते, तस्य अभिनयः जायते स्म इति पठित्वा अनुभूयते। अस्माकं
सम्मान्येन वैदिक शास्त्र विशारदेन गयाचरण त्रिपाठी महोदयेन तत्र पुनः संपाद्य भारतादपि संस्करणं तस्य प्रकाशितं सुपर्णाध्याय इति ग्रन्थस्य। तत्र सर्वं नाट्यरूपं वर्तते। गरुडेन कथम् अमृतम् आहृतं स्वर्गात् इति कथा तु वर्तते, किन्तु मन्त्रेषु संवादः, वैदिक मन्त्रेषु संवादः, कथं कद्रुः कथयति, कथं विनता उत्तरयति इति संवादाः सन्ति, कथं च गरुड, तत्र नाट्यनिर्देशाः अपि सन्ति। तो एतस्य नाट्यस्य तु अभिनयः यज्ञेषु भवति स्म इति कापि अत्यन्तं प्राचीना, that is the oldest surviving specimen of a play in Vedic language that we get. It must be the oldest drama of world literature. इति भारते तादृशं नाटकं प्राप्यते। अनन्तरं च ईसातः पूर्वं या शताब्द्यः सन्ति तासु नाट्यं यादृशं विकसति स्म, तस्य काचन क्षणच्छविः अस्माभिः प्राप्तुं शक्यते। ग्रन्थाः न लभ्यन्ते, नटसूत्रं तु न लभ्यते। सुबन्धुनापि नाट्यशास्त्रं विरचितं, तन्नाट्यशास्त्रमपि प्रणष्टं। सुबन्धुः कश्चन महान् आचार्यः नाट्यशास्त्रस्य आसीत्, बिम्बिसारस्य अमात्यः आसीत् सुबन्धुः। यः महान् सम्राट् बिम्बिसारः अभवत्, बौद्ध धर्मे तेन दीक्षा गृहीता। अनन्तरं तस्य यः मन्त्री सुबन्धुः आसीत्, तस्य उल्लेखः अभिनवगुप्तेन क्रियते, तेन नाट्यशास्त्रं प्रणीतम् इत्यपि। तस्य नाट्यशास्त्रस्य मातृका मध्यकालं यावत् तु शारदातनयादिभिः धार्यते स्म इति अनुमीयते मया, किन्तु इदानीं नाट्यशास्त्रं सुबन्धोः न ज्ञायते। तद् नाट्यशास्त्रं वर्तते, नाट्यकाराः सन्ति। केचन नाट्यकाराः कदाचित् भरतमुनेः प्राग्वर्तिनः सन्ति। भासः कदाचित् आसीत्, नाट्यशास्त्रं यदा भरतमुनेः समागतं तथा प्राग् आसीत्। So there is a very intriguing relationship of Bhasa with Bharatmuni's Natyashastra. And as Sharda Tanaya points out, that we can better understand Bhasa's place on the basis of parameters given by Subandhu. Subandhuna tu Purna Prashant Bhaswar Lalit Samagra iti Panchadha नाटकं प्रतिपादितं। सर्वथा नवीनं वर्गीकरणं सुबन्धुना स्वकीये नाट्यशास्त्रे कृतम् आसीत्। शारदातनयेन भावप्रकाशे स्वप्नवासवदत्तस्य मीमांसा सुबन्धोः नाट्यानुशास्त्रेण कथं विधातुं शक्यते इति तेन तत्र प्रतिपादितम्। अत्यन्तं मार्मिकं तेन तत्र प्रसङ्गाः मार्मिकतया उद्घाटिताः स्वप्नवासवदत्तस्य। कश्चन प्रसङ्गः तत्र पास्यसि यत् स्वप्नवासवदत्तम् इदानीं वर्तते तस्मिन् न प्राप्यते, किन्तु शारदातनया उल्लिखति यत् तिलकं दृष्ट्वा उदयनः अनुमिनोति। पद्मावतौ ललाटे तिलकं दृष्ट्वा उदयनः कथयति यत् एतादृशी तिलकरचना तु वासवदत्ता एव कर्तुं शक्नोति इति संवादम् असौ तत्र स्वप्नवासवदत्तायाः उद्धरति इति। अस्य प्रसङ्गस्य कथं मीमांसा सुबन्धोः नाट्यशास्त्रानुसारेण कर्तुं शक्यते इति तत्र प्रत्यपादि शारदातनयेन। तो एवं तत्र नाट्यशास्त्रं वर्तते, नटसूत्रं वर्तते, सुबन्धोः नाट्यशास्त्रं वर्तते, भासादयः केचन नाट्यकाराः सन्ति। तदनुसारेण नाट्यशास्त्रस्यापि रचना भवति। नाट्यस्य परम्परा सम्पन्ना वर्तते आवैदिककालात्। ईसातः पूर्ववर्तिनीषु शताब्दीषु सा परम्परा तत्र नाट्यशास्त्रकारेण सम्यक् संगृहीता। नाना परम्पराः नाट्यशास्त्रकारैः तत्र संगृहीताः सन्ति स्वकीये ग्रन्थे इति। प्राचीनकाले कश्चन अत्यन्तमेव विचारणीयः सम्बन्धः वर्तते नाट्यशास्त्रस्य भारतीय नाट्यपरम्परया। अनन्तरं च यः कालः समायाति तत्र इदं वैशिष्ट्यं यत् नाट्यशास्त्रेण यत् उपदिश्यते नाट्यं तत्तु मार्गनाट्यं वर्तते। प्रायशः देशज परम्पराणामपि परामर्शं विधत्ते भरतमुनि। He speaks of the deshi forms of theatre and तत्र लक्ष्यते नाटिकाप्यत्र संकीर्णानि निवृत्तये, तत्र संकीर्णानि रूपकाणि सन्ति इति तत्र संकेतः वर्तते। भरतस्यैव शिष्यैः तत्र शिल्पकं प्रयोजितम् इति भरतमुनिना कथितं यत् एतत् शिल्पकं वर्तते। ग्राम्यधर्म विडम्बकं तत्र वर्तते, तत्र विडम्बनशैली भवति इति शिल्पकं नाम किञ्चित् उपरूपकं परस्तात् परिभाषितम् इति। नाना लोकरूपाणि लोकनाट्यरूपाणि तत्र भरतमुनेः काले नाट्यशास्त्र प्रणयन काले सन्ति, किन्तु भरतमुनिना या परंपरा परिष्क्रियते सा तु मार्ग परंपरा वर्तते, कश्चन देशी परंपरा वर्तते। सो दिस इंटरप्ले एंड इंटरेक्शन बिटवीन मार्ग एंड देशी
that continues throughout a few centuries, beginning from the Christian era to 10th, 11th, 12th centuries. There is a continuous interaction between the Marga and Deshi in the theatre traditions of India. Natya Shastra plays a key role. Natya Shastra, even as a text, plays a key role in this whole very creative and very urvar, you can say, exchange of these two traditions, Marga and Deshi. So, and this has been a mark of our tradition also. So, tatra Natya Shastre nana kotaya santi yasu देशी प्रतिफलिता दृश्यते अस्माभिः नाट्यायितं वर्तते वाक्याभिनयेषु धर्मी या प्रतिपादिता तत्र लोकधर्मी नाट्यधर्मी इति द्विविधा या धर्मी प्रतिपादिता तत्रापि प्रवृत्तिर्या प्रतिपादिता तत्र लोकात् कथं प्रवृत्तीनां स्वरूपं ज्ञेयम् इति भरतमुनिः कथयति मानुषी सिद्धि देवी सिद्धि इति द्विविधा या सिद्धि प्रतिपादिता तत्र मानुषी या सिद्धिर्भवति तत्र यादृश अनुभवः भवति प्रेक्षकाणां चेतनायां देवी सिद्धौ तु तादृशा अनुभवः तथा न स्यात् भिन्नः अनुभवः स्यात् इति मानुषी सिद्धिर्यदा भवति तदानीं तु लोकनाट्यानि कदाचित् प्रयुक्तानि भवन्ति इति प्रतीयते अनन्तरं च अष्टम नवम शताब्दीतः नाना नाट्यरूपाणि लोकेषु यानि प्रचलितानि अभवन् तेषां नाट्यरूपाणां नाट्यशास्त्रानुसारेण परिष्कारः इति कश्चन महान् पदक्षेपः सञ्जातः विशिष्य केरलेषु केरलानां तु अतिमहदवदानं वर्तते नाट्यशास्त्र परम्परायां तत्र नवम शतके कुलशेखरवर्मणा नृपतिना तत्र कूडियाट्टं परम्परायाः यः उन्मेषः कारितः तत्र नाट्यशास्त्रादपि तेन तत्त्वानि आविष्कृत्य तत्र सम्यक् रूपेण स्थापितानि किन्तु किञ्चित् प्रस्थानविशेषः तेन निर्मीयते ततः प्राक् यादृशं नाट्य प्रस्थानं वर्तते तस्य किञ्चित् स्वरूपं तु ज्ञातुं शक्यते किन्तु यथा कूडियाट्टम् नवम शतकात् दशम शतकात् इदानीं यावत् प्रयुज्यते तथा तादृशं संस्कृतनाट्यस्य स्वरूपम् भरतमुनेः यत् प्रयुज्यमानम् आसीत् तस्य जीवत् स्वरूपम् अस्माभिः इदानीं न प्राप्यते किन्तु तस्य किञ्चित् क्षभिः अस्माभिः अनुमातुं शक्यते उल्लेखाः तत्र सन्ति यद् इदं नाट्यं प्रयुक्तं कुट्टनीमठ महाकाव्ये तत्र काश्याः विश्वनाथ मन्दिरे कथं रत्नावली अभिनीता तस्य विस्तृतं वर्णनं वर्तते तत्तु भिन्नया शैल्या तत्र प्रणीतं तत्र कूडियाट्टं नास्ति तत्र अन्या शैली काचन वर्तते भवभूतिः यथा निर्दिशति यद् मम मदीयानि नाटकानि कथं प्रयुज्येरन् तत्र काचन शैली वर्तते तथा देवमन्दिरेषु देवालयेषु यानि नाट्यानि प्रयुज्यन्ते तासु कीदृशी नाट्यशैली वर्तते नाट्यशास्त्रं तत्रापि प्रतिफलितं किन्तु नाट्यशास्त्रस्य सिद्धान्ताः ते नाना प्रस्थानेषु विकासं प्रपेदिरे एतासु शताब्दीषु प्रथम शताब्दीतः नवम दशम शताब्दी पर्यन्तं तेषाम् अस्माभिः काचन छविः विलोकयितुं शक्यते कालिदासस्य रूपकेषु वा स्यात् विक्रमोर्वशीये तु कथं नाट्यं भवति त्रोटकं नाट्यं कथं भवति कथं गीतानि ध्रुवा तत्र प्रयोज्यन्ते तेषां नामानि कालिदासेन दत्तानि तत्र लोकभाषा कथं तत्र प्रयुज्यते अपभ्रंश भाषा तत्र समागता मी जाणियो मी लोचनी नीयर कोई हरेव जावन घनतड़ श्यामलु धाराधर वर्षे इति दोहा छन्दसि तत्र अन्यैव भाषा एवं तु प्राकृत भाषा अपि तथा नास्ति इति लोकभाषाणाम् उपादेयता तत्र संस्कृत नाटकेषु समागता वर्तते इति या परंपरा तत्र विकसिता वर्तते तत्र यानि क्षेत्रीय नाट्यानि सन्ति तानि विलसन्ति नाना क्षेत्रेषु in different regions the regional theaters are developing and they are continuously interacting with Bharat Muni's Natya Shastra and Bharat Muni's Natya Shastra and its tradition, a very rich tradition where so many texts have been written in the tradition of Bharat Muni. There is a Jaya Senapati, there is a Sharda Tanaya who is authoring a Bhav Prakasha and Ratta Sangraha and Narta Ratnavali. All these around 100 texts are there up to 19th century. They are taking notice of the diverse regional theaters. They are categorizing them
तत्र रासकं वर्तते, तत् दण्डरासकं वर्तते। इदानीं दाण्डिया रास इति कथ्यते, तत्र जायसेनापतिना अन्यैश्च रासकम् इति परिभाषितं, दण्डरासकम् इति परिभाषितं। तत्र चिण्टु नृत्यं वर्तते, बहूनि नृत्य बहवः नृत्यप्रकाराः तत्र सन्ति। तेषां वर्गीकरणं, तेषां परिभाषाकरणम् एतैः शास्त्रकारैः सम्यक् कृतं। तैस्तु स्वकीयं दायित्वं निर्व्यूढं, किन्तु परस्तात् आधुनिके काले तस्याः परम्परायाः कश्चन लोपः संजातः, यथा वर्खेडी महोदयैः कथितं। यानि नाना क्षेत्रीय रूपाणि सन्ति, उत्तरेषु कश्मीर देशेषु भाण्ड पथेर्, भाण्ड इति इदानीमपि प्रयुज्यते। तत्र किञ्चित् नाट्यशास्त्रस्य वैशिष्ट्यं परिलक्ष्यते। नॉर्थ ईस्ट मध्ये उत्तर पूर्व प्रदेशेषु अंकिया नाट वर्तते, असम प्रदेशस्य लाइहरोबा वर्तते, बारे छहरिया भावना वर्तते। अत्यन्तमेव रुचिकराणि नाट्यरूपाणि इमानि सन्ति। तत्र नाट्यशास्त्रं प्रतिफलितं वर्तते इति तु प्रत्यक्षम् अवलोकयामः। किञ्चित् यदि समयः भवति तर्हि अहं कथयिष्यामि। मणिपुरी रासक परंपरा वर्तते, इदानीमपि तथैव प्रयुज्यते। उत्तर भारते अस्माकं प्रदेशेषु रामलीला, रासलीला, स्वांग, नौटंकी प्रभृतीनि नाट्य रूपाणि तत्र आसन्। यस्मिन् प्रदेशे अहं निवसामि तत्र माच, मध्य प्रदेशे माच इति रूपं, छत्तीसगढ़े नाचा इति नाट्यरूपं, राजस्थानेषु खयाल इति नाट्यरूपं। यदा समापनीयं तदा वक्तव्यं, यतोहि अथवा अन्यथा 15 निमेषेषु समापयिष्यामि। यतोहि मध्ये मध्ये कश्चन विघ्नः समायाति, केषाञ्चित् माइक म्यूट न कृतं। गुजरात प्रदेशे भवई इति नाट्यं वर्तते। आंध्र प्रदेशे, कर्नाटक देशेषु हरिकथा, यक्षगान, कुचिपुड़ी इति नाट्यरूपाणि, नाट्य नृत्य रूपाणि सन्ति। केरल प्रदेशे, तमिलनाडु प्रदेशेषु कृष्णाट्टम, रामाट्टम, तेरुकुट्टु, कथकली, वीथी नाटकम, कूडियाट्टम, भागवत मेला, यक्षगानादीनि नाट्यानि सन्ति। तो तेषां केचन विशेषाः सन्ति, ते नाट्यशास्त्रेणापि संयुज्यन्ते, सम्बन्धं ते धारयन्ति। तत्र समानानि कानिचित् तत्त्वानि सन्ति। एतेषु क्षेत्रीय नाट्यरूपेषु नाट्यशास्त्रस्य या मार्ग परंपरा वर्तते, उभयोर्मध्ये विशेषोपि वर्तते, साम्यमपि महद् वर्तते। एतद् अस्माभिः विचारणीयं। किं किं तैः नाट्यशास्त्रस्य यत् थ्योरेटिकल फ्रेमवर्क आसीत्, नाट्यशास्त्रस्य यः सैद्धान्तिक्य अवधारणाः सन्ति, ये राद्धान्ताः भरतमुनेः सन्ति, तेषां कथं प्रतिफलनम् एतेषु क्षेत्रीय नाट्यरूपेषु जातम्, और किं च तैः स्वकीयः विशेषः तत्र आपादितः इति अस्माभिः चिन्तनीयम्। तत्र विशिष्य तु यथा मया कथितं यत् पूर्वरङ्गः आदौ करणीयः इति या काचन अवधारणा भरतमुनिना प्रदत्ता वर्तते, सा तु सर्वेषु क्षेत्रीय नाट्यरूपेषु प्रतिफलिता वर्तते। सर्वत्र पूर्वरङ्गः येन केनापि विधिना भवत्यैव। तत्र विशेषाः सन्ति, कर्मकाण्डः तत्र किञ्चित् विभिद्येत, किन्तु नाट्यारम्भात् पूर्वं पूर्वरङ्गः सम्पादनीयः, नामान्तरेण सम्पादनीयः। किन्तु भरतमुनेः या भावना वर्तते सा पूर्वरङ्गविधौ अवश्यं तत्र अंकिया नाट रूपं वा स्यात्, मणिपुरी शैली नाट्यरूपं वा स्यात्, अन्यत्र वा कुडियाट्टं प्रभृतीनि यानि नाट्यरूपाणि सन्ति तत्र वा स्यात्, किन्तु आदौ पूर्वरङ्गः सर्वत्र प्रयुज्यते। तस्य पूर्वरङ्गस्य विशदं स्वरूपं तु भरतमुनिना पंचमे अध्याये नाट्यशास्त्रस्य यथा प्रतिपादितं, तत्र ये ऊनविंशतिः अंगानि भरतमुनिना यानि प्रतिपादितानि, तेषु कानिचित् अंगानि अस्मिन् नाट्यरूपे वर्तन्ते, अन्यानि अंगानि अस्मिन् नाट्यरूपे अनुष्ठीयन्ते इति तु पश्यामः। किन्तु तत्र परंपरा यथा कथञ्चित् पूर्वरङ्गस्य सर्वैः अभ्यस्यते इति वयम् अवलोकयामः। रसस्य यत् स्वरूपं वर्तते तत्तु विलक्षणम् अस्माकं विलक्षण सिद्धान्तः वर्तते अस्मत् परंपरायाम्। अन्यत्र वेस्टर्न थिएटर मध्ये, पाश्चात्य नाट्य परंपरायां तथा नाट्यानुभूतेः स्वरूपं न प्रतिपादितं। वर्खेडी महोदयैरपि कथितं यत् पुरुषार्थ बोधः अवश्यं जायते। यदा यदा रसानुभूतिर्भवति तदा पुरुषार्थ बोधः जायते। तत्र 4 मूलरसाः सन्ति, तेषु प्रत्येकं पुरुषार्थ विशेषेण संबध्यते। शृंगार कामपुरुषार्थेन, वीररसः
धर्म पुरुषार्थेन, रौद्रस अर्थ पुरुषार्थेन, विभत्सो रसस्य मोक्ष पुरुषार्थेन अवश्यं संबध्यते। तत्र पुरुषार्थस्य प्रवृत्ति अवश्यं स्यात्। यदि रसानुभूतः एतेषां रसानाम् अनुभवः यदि भवति तर्हि पुरुषार्थ बोधः अवश्यं भवेत्, अन्यथा तु रसानुभूतिः न स्यात्, केवलं चित्तरञ्जनं स्यात्। यथा हॉलीवुड बॉलीवुड चित्रपटेषु वयं चित्तरञ्जनं कुर्मः, आधुनिक रंगमंचे कदाचित् चित्तरञ्जनं कुर्मः, किन्तु पुरुषार्थबोधः तत्र अवश्यं न भवति। रसस्य यदा अनुभूतिर्भवति तदा पुरुषार्थबोधः स्यात् इति या अवधारणा वर्तते। अन्यच्च दिक्कालयोः यादृशं प्रतिफलनम्, दि रिफ्लेक्शन ऑफ टाइम एंड स्पेस इति यथा भवति अस्मत् परंपरायां नाट्यशास्त्रस्य यह मार्ग परंपरा वर्तते तत्र वा स्यात्, या याः देश्यः परंपराः सन्ति तासु वा स्यात्, किन्तु दिक्कालयोः किंचित विलक्षणं प्रतिफलनं तत्र भवति। तत्र समयः एकरेखिकतया न प्रचलति। there is no unilinear movement of time. Tatra this non-linear concept of time and space. इति उदाहरणैः स्पष्टीकर्तुं इदानीं समयः न वर्तते, किन्तु सर्वेषु क्षेत्रीयरूपेषु अयम् अभ्यासः प्रतिफलितः वर्तते। यत् चक्राकार गति समयस्य तत्र कुडियाट्टं वा स्यात्, अन्यानि क्षेत्रीय नाट्यरूपाणि स्युः। सर्वत्र नाट्यशास्त्रस्य इयं या तत्र काल विषये मुनिना बहु कथितं, काल प्रकर्षः कथं करणीयः। पंचसु निमेषेषु यः प्रसंगः लौकिके जगति भवति स पंचसु होरासु मया तत्र विस्तारयितुं शक्यते इति कालं नर्तयति नर्तकः, अभिनेता स्वकीये हस्ते कालं स्थाप्य असौ नर्तयति। इति यत् स्वरूपं वर्तते दिक्कालयोः प्रतिफलनस्य, तत् नाट्यशास्त्र परंपरायां क्षेत्रीय नाट्य रूपेषु एतेषु रीजनल थिएटर रूपेषु परिलक्ष्यते। एवं च या आंगिक विधयः सन्ति, आंगिकस्य तु नाना कोटयः भरतमुनिना अत्यन्तं सूक्ष्मतया प्रतिपादिताः सन्ति। 64 हस्ताः सन्ति, 13 शिरोभेदाः सन्ति, एवं 36 दृष्टिभेदाः सन्ति। एते सर्वे प्रायशः अभ्यस्यन्ते एतेषु क्षेत्रीय नाट्य रूपेषु। ग्रंथाः अपि परस्तात् ताः अभिनय कोटिः अधिकृत्य विरचिताः। अभिनय दर्पणो वा स्यात्, हस्तमुक्तावली वा स्यात् इति क्षेत्रीय नाट्यरूपाणां कृते पृथक् ग्रंथाः अपि सन्ति। तेषां सर्वेषाम् उपजीव्यं तु भरतमुनेः नाट्यशास्त्रमेव वर्तते। अभिनय दर्पणो वा स्यात्, हस्तमुक्तावली वा स्यात्, किन्तु अभिनयस्य आंगिकस्य कोटीनां विस्तारः विकासः बालराम भरतं भवत् यथा कृतम्। अस्माकं ये चाक्याराः वा सन्तु, ये नृत्य विशारदाः नृत्य प्रयोजकाः वा सन्तु, तैः कथं नवीनाः कोटयः उद्भाविताः, तत्र विकासं प्रापिता भरतनाट्यस्य, भरतमुनेः नाट्यशास्त्रस्य परंपरा इत्यपि अस्माभिः तत्र ज्ञातुं शक्यते। इदानीं तु संक्षेपेणैव वच्मि। क्षेत्रीय रूपाणां या परंपरा वर्तते सा क्वचित् नृत्तप्रबन्धाः इमे सन्ति, क्वचित् गेयरूपकाणि इमानि सन्ति, क्वचित् उपरूपकाणि सन्ति इति नामभेदैः शास्त्रकारैः इमे सर्वे भेदाः प्रतिपादिताः सन्ति। रासक, डोम्बी, प्रस्थान, भाणिका, भाण, शिल्पक, हल्लीसक, रामाक्रीड, डोम्बिका, डोम्बी, श्रीगदित, भाण, भाणी, प्रस्थान, रासक, बहवः प्रायशः 40 प्रायाणि एतानि उपरूपकाणि मया संकलितानि। केनचित् 16 सन्ति, केनचित् 18 सन्ति, केनचित् 30 सन्ति, केनचित् 32 सन्ति इति पृथक् पृथक् शास्त्रकाराः एतेषां लक्षणानि कुर्वन्ति, किन्तु संख्या तु भूयसी किल एतेषां वर्तते। एतानि सर्वाणि उपरूपकाणि क्षेत्रीय नाट्यरूपाणि वा व्यवहारे नाना सहस्रादिभ्यः अभ्यस्यन्ते स्म, अनुष्ठीयन्ते, प्रयोज्यन्ते स्म। नाट्यशास्त्रेण सह तेषां कश्चन दृढीयान् सम्बन्धः आसीत् इत्यपि अस्माभिः वक्तुं शक्यते। इदानीं विस्तराय अवकाशो न वर्तते सोदाहरणं विवेचनं कर्तुं, यतोहि कालातिपातो जायते इति मन्ये। अन्यैरपि विद्वद्भिर्वक्तव्यं स्यात्। मम ग्रन्थेषु क्वचित् क्वचित् मया एते विषयाः विस्तरेणापि परामृष्टाः सन्ति। इदानीं विस्तारं परिहृत्य परस्ताद् यः आधुनिकः कालः विजृम्भते तस्य विषये किञ्चित् विमर्शं
कुर्मः। तत्र आधुनिके काले किं सञ्जातं यत् नाट्यशास्त्रस्य या जीवन्ती परंपरा आसीत् तस्याः किञ्चित् लोपः विशिष्य उत्तरभारतेषु सञ्जातः। दक्षिणेषु केरले क्वचित् सा परंपरा विशिष्य जीवन्ती आसीत् कुडियाट्टं नाट्यरूपे, किन्तु कुडियाट्टं नाट्यपरम्परायां समग्रं नाट्यशास्त्रं नैव विश्राम्यति इति मम विश्वासः वर्तते। नाट्यशास्त्रस्य परंपरा भूयसी परंपरा वर्तते, यतोहि अभिज्ञानशाकुन्तलं तैः नैव प्रयोज्यते। अभिज्ञानशाकुन्तलस्य कृते पृथक् किञ्चित् नाट्य विशिष्टं नाट्यस्वरूपं तस्य स्यात्, यतोहि तत्र तत्र समावेशः कर्तुं न तस्मिन् नाट्यरूपे एतादृशानां ये महतां रूपकाणां तेषां तत्र समावेशः तथा कर्तुं न शक्येत इति प्रतीयते। तो काचन मार्गपरम्परा या वर्तते तस्याः अभ्यासः पूर्वम् आसीदेव, इदानीम् आधुनिके काले समायाते। The rediscovery of Natya Shastra in modern period, that has been one of the most exciting events in the global cultural history to me. Natya Shastra यदा पुनराविष्कृतः, यदा विलियम जोन्स महोदयेन कालिदासस्य अभिज्ञान शाकुन्तलं सानुवादं मूल पाठ सहितं प्रकाशितं, सापि काचन क्रांतिकारिणी घटना विश्वस्य इतिहासे बभूव इत्यपि सोदाहरणं मया प्रतिपाद्यते। यदा नाट्यशास्त्रं ग्रन्थरूपेण आधुनिक विश्वे पुनः आविष्कृतं प्रकाशितं, सापि घटना एतादृशी बभूव यत् विश्वस्मिन्नपि विश्वे महत् परिवर्तनं तया जातम् इति अस्माभिः विचारणीयं। किन्तु ततोपि प्राक् नाट्यशास्त्रस्य ग्रन्थरूपेण प्रकाशनात् प्रागपि केचन विचारकाः, केचन रचनाकाराः तथा आसन्, ये अनुभवन्ति स्म यत् अस्माकं भारतीय नाट्यपरम्परा यूरोप नाट्यात् विभिन्ना वर्तते। तेषु रवीन्द्रनाथ्यगोरः, तस्य लेखा यदा मया पठ्यन्ते भरतमुनिमेव पुनराविष्करोति इति प्रतीयते। तेन नाट्यशास्त्रं नाधीतं, किन्तु अत्यन्तं मार्मिकतया कथं यथार्थवादिनी शैली नाट्यस्य अनुभूतिं हन्ति इति असौ अत्यन्तं रमणीयतया प्रतिपादयति। एतद्यत् ड्राप् कर्टेन् वर्तते, एतद्यत् प्रोसेनियम थिएटर वर्तते, तेन नाट्यानुभूतिः बाध्यते इति रवीन्द्रनाथः कथयति। मम नाट्यं भिन्नं स्यात् इति कथयति, किन्तु रवीन्द्रनाथस्य काले यद्यत् असौ कथयति सा नैव बुध्यते जनैः, सम्यक् न ज्ञायते। तस्य तथा असौ ऋषिकल्पः आसीत्, तस्य तथा तत्त्वावगाहिनी दृष्टिः आसीत्। अनन्तरं शम्भुमित्रेण यदा रक्तकर्वीति नाट्यं तस्य प्रयोजितं, विस्मिताः सर्वे यत् एतादृशं नाट्यं भवति, एतस्य तु एतस्य नाट्यस्य अनुभूतिस्तु विलक्षणा काचन अनुभूतिर्वर्तते। तदा केनचित् समीक्षकेण कथितं, येन नाट्यशास्त्रमपि परस्ताद् अधीतं, तेन कथितं यत् नाट्यशास्त्रे भरतमुनिना यद् रसस्य स्वरूपं प्रतिपादितं तत् शम्भुमित्रस्य रक्तकौरवी प्रयोगेण प्रयोगकाले अस्माभिः अनुभूतं। तो अजानतापि तेन नाट्यशास्त्रं स्पृष्टं, नाट्यानुभूतिः तेन तथा प्राप्ता, अधिगता तस्मिन् नाट्यप्रयोगे या भरतमुनि सम्मता आसीत्। अनन्तरम् अस्माकं हिंदी भाषायां केचन महान्तः साहित्यकाराः, युगप्रवर्तकाः साहित्यकाराः केचन, तेपि तदेव कथयन्ति यत् भरतमुनिः कथयति स्म, किन्तु नाट्यशास्त्रस्य समग्रं पुस्तकं तेषां सविधे नास्ति। भारतेन्दुः, तेन नवीनं नाट्यशास्त्रं हिंदी भाषायां रचितं, यद् अस्माकं नाट्यशास्त्रं भिन्नं स्यात्, यूरोप शैली या वर्तते तया भिन्नम् अस्माकं नाट्यशास्त्रं स्यात्। तस्य निबन्धाः सन्ति। सोपि स्वयमेव महान् नाट्यकारोऽपि वर्तते, एवमेव जयशंकर प्रसादः। एते अत्यन्तं प्रतिभाशालिनः तत्त्वदर्शिनः नाट्यकाराः, विचारकाः, चिन्तकाः सन्ति। जयशंकर प्रसादः यद्यत् कथयति स भारतीय नाट्यस्य या मूला परंपरा वर्तते तामसौ स्पृशति इति एते प्रयत्नाः सञ्जाताः नाट्यशास्त्रस्य आधुनिके काले आविष्कारात् पूर्वं। किन्तु नाट्यशास्त्रं यदा आविष्कृतं, ग्रन्थरूपेण पुनः प्रकाशितं, तदा तु महत् परिवर्तनम् अजायत। अस्माकं यः मनोधर्मः नष्टः आसीत्, यथा वर्खेडी महोदयैः अत्यन्तं रमणीयतया उक्तं यद् 18 शतके ऊनविंश शतके च अस्माकं मनोधर्म एव नष्टं, यत् औपनिवेशिकः कालः यः समागतः, तस्य विजृम्भणेन अस्माकं यत् स्वराज्यम् आसीत्, कलाक्षेत्रे अपि अस्माकं स्वराज्यम् आसीत्, तस्य प्रतिष्ठा
अस्माकं नष्टा, इदानीं तस्य पुनः प्रतिष्ठा कथं कर्तुं शक्यते इति काचन संभावना उन्मीलति। तत्र तस्या संभावनाया उन्मीलनाय ये नाट्यशास्त्रस्य अध्येतारः विद्वांसः सन्ति तेषां प्रयत्नाः इति एका दिक् अभवत्। तत्र क्रिस्टोफर बिर्स्की महोदयः पोलेण्ड् देशवास्तव्यः, तत्र एफ.पी.जे. क्वाइपर महोदय हालैंड देश वास्तव्य, पी राघवन महोदय, कपिलावात्स्यायन महोदय, एते महान्तः अध्येतारः विद्वांसः सन्ति नाट्यशास्त्र विषये। तैः यथा अस्य परम्परायाः पुनः प्रकाशः कारितः तस्यापि प्रभावः नाट्यशास्त्र परम्परायाः पुनराविष्काराय आधुनिक रङ्गमञ्चस्य कृते तस्याः परम्परायाः पुनराविष्काराय तस्याः अपि प्रभावः तस्य कार्यस्य तेषां यानि विद्वत्तापूर्णानि तेषां कार्याणि शोधकार्याणि आसन् एतेषां विदुषां तेषां प्रभावः कश्चन आसीत्। तस्यैव कारणम् एतद् अस्माभिः परिलक्ष्यते यत् समग्रेऽपि भूमण्डले केचन महान्तः नाट्यनिर्देशकाः परोक्षरूपेण वा प्रत्यक्षरूपेण वा नाट्यशास्त्रेण प्रभाविताः परिलक्ष्यन्ते। बर्तोल् ब्रेख्त् महोदयः स्यात्, स्तानिस्लावस्की महोदयः स्यात्, आर्थो फ्रांस देशवास्तव्य महान् नाट्यनिर्देशकः पीटर ब्रूक् महोदयो वा स्यात्, पोलेण्ड् देशस्य ग्रोतोव्स्की महोदयो वा स्यात्। एते परोक्षतया नाट्यशास्त्र परम्परायाः यद् रूपम् एशियायाः नाना देशेषु प्रसृतं तेन प्रभाविताः क्वचित् दृश्यन्ते। तो नाट्यानुभूते यत् स्वरूपं तत्तु पश्चिमदेशेषु प्रचलिताया यथार्थवादी नाट्य शैल्या भिन्नं स्यात् इति एतेपि अनुभवन्ति तथा प्रतिपादयन्ति। अनन्तरं च रिचर्ड् शेखनर, यूजिनो बार्बा, मार्था अष्टन् इत्यादयः ये नाट्यनिर्देशकाः पाश्चात्यदेशानां सन्ति ते क्वचित् प्रत्यक्षं संवादमपि विदधति भरतमुनेः नाट्यशास्त्रेण। भारतदेशस्य महान्तः नाट्यनिर्देशकाः सन्ति। विजया मेहता महोदया सा नाट्यशास्त्रमेव उपजीव्य अभिज्ञानशाकुन्तलं मुद्राराक्षसं च प्रयुनक्ति। शान्ता गांधी महोदया महती नाट्यनिर्देशिका असौ वर्तते। तया तु बहवः संस्कृत नाट्यविशेषाः बहूनि संस्कृतरूपकाणि तया विक्रमोर्वशीयं वा स्यात्, कर्णभारं वा स्यात्, उरुभङ्गं वा स्यात्, नाट्यशास्त्रशैल्या कथम् एतेषां प्रयोगाणां संस्कृतरूपकाणां प्रयोगः स्यात् इति विचारः इदानीम् आरब्धः। एते नाट्यनिर्देशकाः प्रयोगं तथा कुर्वन्ति। नवीनेषु नाट्यनिर्देशकेषु के.एस्. राजेन्द्रन् स्यात्, भारतरत्न भार्गवः स्यात्, कमलेश दत्त त्रिपाठी वा स्यात्, केरल प्रदेशेष्वपि मुरली माधवन महोदयो वर्तते, सुरेश शर्मा वर्यः वर्तते। एते नाट्यनिर्देशकाः। मम प्रदेशे कमल वासिष्ठ महोदय नाट्यशास्त्रस्य अध्येता वर्तते। नाट्यशास्त्रस्य कथं प्रतिफलनं मम प्रयोगेषु भवति इति चिन्तयति, तदनुसारेण रङ्गमञ्चं निर्माति, प्रयोगं करोति। अत्यन्तमेव विलक्षणः नाट्यनिर्देशकः असौ वर्तते। प्रायशः बहिः प्रदेशेषु न ज्ञायते, किन्तु तलावगाहिनी तस्य दृष्टिः वर्तते। संस्कृतभाषायामेव तेन नाट्यानि मृच्छकटिकं वा स्यात्, विक्रमोर्वशीयं वा स्यात्, कुन्दमाला वा स्यात्, तेन नाट्यशास्त्रसम्मतविधिना नाट्यशास्त्रसम्मतं रङ्गमञ्चं निर्माय नाट्यमण्डपं निर्माय तेन प्रयोगाः कारिताः। एतादृशाः प्रयोगाः अस्माकं काले भवन्ति। तेन नवीनाः सम्भावनाः नाट्यशास्त्रस्य कथम् आधुनिकनाट्ये प्रतिफलनं भवेत् इति अस्यां दिशि एताः सम्भावनाः उन्मीलिताः। इयं तु एका सम्भावना एवमपि वर्तते यत् संस्कृतरूपकाणां प्रयोगः नाट्यशास्त्रसम्मतविधिना भवेत्, किन्तु अन्यासां भाषाणां यानि रूपकाणि सन्ति, यानि आधुनिकानि भाषान्तररूपकाणि सन्ति, तेषामपि प्रयोगः नाट्यशास्त्रविधिना नाट्यशास्त्रसम्मतविधानेन कर्तुं शक्यते वा न वा इति धिया प्रयोगाः अभवन्। कारन्तमहोदयेन तु वर्णमन् इति मेघबेत् रूपकस्य हिंदी भाषानुवादः यक्षगानपद्धत्या प्रयुक्तः। यक्षगानमपि किञ्चित् नाट्यशास्त्रसम्मतमेव नाट्यप्रकारः वर्तते। तो तया शैल्या तेन वैदेशिकं नाट्यं प्रयुक्तं, किन्तु वैदेशिकानि वा नाट्यानि स्युः, हिंदी मराठी भाषयोः नाट्यानि अन्यासां भाषाणां वा रूपकाणि स्युः, एते नाट्यशास्त्रसम्मतविधिविधानेन प्रयोक्तुं शक्यन्ते इति काचन संभावना इदानीम् उन्मीलति। तथा प्रयोगाः अपि इदानीं भवन्ति। इदानीं युवानः नाट्यनिर्देशकाः अस्मिन् क्षेत्रे प्रयोगरताः दृश्यन्ते। तेषां नामानि कीर्तनाय इदानीम् अवकाशः न वर्तते, किन्तु संस्कृत रङ्गमञ्चः
इति काचन विशिष्टा संज्ञा इदानीम् अस्मिन् सर्वे विचार मंथने विचार सागर मंथनेन समायाता. So the Sanskrit theatre emerged as a term for the theatre which is done as per the norms, as per the vision and worldview of Bharat Muni. That we will call a Sanskrit theatre, be it a Sanskrit drama or a drama of any other language. If you perform a Sanskrit play on a proscenium in the realistic style of a European, the way the European plays are performed, that to me will not be Sanskrit theatre at all. पूर्वम एतादृशाः अपि अभिनयाः संस्कृत रूपकाणां क्रियन्ते स्म, इदानीमपि क्रियन्ते, यत् आधुनिक्या शैल्या ड्रॉप कर्टेन द्वारेण तथा दृश्य परिवर्तन द्वारेण सर्वथा यथार्थं रंगमंचम निर्माय संस्कृत रूपकस्य अभिनयः क्रियते, किन्तु तत्तु सर्वथा संस्कृत रंगमंचो न भवति. तत्र यूरोप शैल्या संस्कृत नाटकस्य अभिनयः कदाचित् स्यात्, सोऽपि भवतु, तस्यापि कृते अवकाशः स्यात्. भरतमुनिरपि एतादृशम् अवकाशं प्रददात्येव, किन्तु भरतमुनिः यादृशं रंगमंचम् अभिप्रैति, तद् रंगमंचं तन्नाट्य मंडपं निर्माय तया शैल्या आंगिकं च सर्वं च विधिविधानं च अनुसृत्य तस्य यद् रसस्वरूपं वर्तते तं विभाव्य यदि नाट्यं प्रयुज्यते, कामं संस्कृत रूपकं वा स्यात् वैदेशिकं वा रूपकं स्यात्, तत्तु संस्कृत रंगमंच संस्कृत थिएटर इति वक्तुं शक्यते. इति संस्कृत थिएटरस्य संस्कृत रंगमंचस्य काचन महती संभावना इदानीं जागरिता अस्माकं आधुनिके काले. तत्र यस्यां संस्थायां वर्खेडी महोदयाः राराजन्ते तस्यापि महद् योगदानं वर्तते. तत्र कौमुदी महोत्सवः प्रायशः 18 वर्षेभ्यः प्रयुज्यते. तत्र अष्टोत्तर 2000 वर्षात् त्रयोदशोत्तर 2000 वर्षं यावत् ये प्रयोगाः तत्र कारिताः, तेषु ये दृष्टिसम्पन्नाः दक्षाः नाट्यनिर्देशकाः अस्माकं कालस्य आसन्, तान् आहूय कथं संस्कृतरूपकाणां प्रयोगः नाट्यशास्त्रसम्मतया शैल्या कर्तुं शक्यते इति संभावना अस्माभिः विचारिता. तत्र बहुवारं कवालं नारायण पणिक्कर महोदयः आमन्त्रितः, तस्य नाट्यान्यपि तत्र प्रयोजितानि. के.एस्. राजेन्द्रन् महोदयः तत्र आहूतः, तस्य कार्यशाला तत्र संयोजिता. इदानीं केन्द्रीय संस्कृत विश्वविद्यालयस्य नाना परिसरेषु ये छात्राः नाट्यानि कुर्वन्ति, तत्र विलक्षणः अनुभवः अस्माभिः प्राप्येत. यतोहि तैः प्रशिक्षणम् इदानीं प्राप्तं. नाट्यशास्त्रस्य काचन परम्परा तेषु क्षेत्रीयनाट्यपरम्परा वा स्यात्, कुडियाट्टं शैल्या केचन दीक्षिताः सन्ति, केचन यक्षगान शैल्या प्रशिक्षिताः सन्ति, किन्तु नाट्यशास्त्रं नाना रूपेषु तत्र एतेषाम् अस्माकं छात्राणां प्रयोगेषु उन्मीलति इति प्रसन्नतायाः कश्चन विषयः वर्तते. केचन तत्र त्रयः पक्षाः सन्ति या संभावनाः इदानीम् उन्मीलन्ति. प्रथमं तु संभावना या वर्तते यद् नाट्यशास्त्रस्य द्वितीये अध्याये यः नाट्यमण्डपः निर्धारितः वर्तते, प्रतिपादितः वर्तते, तदनुसारेण नाट्यमण्डपस्य निर्माणं क्रियेत. तत्तु इदानीं यावत् न जातं. विचारः क्रियते यदि इदानीं विकृष्ट मध्ये नाट्यमण्डपं निर्मीयेत, तस्मिन् विकृष्ट नाट्यमण्डपे यथा मत्तवार्णी भरतमुनिना प्रतिपादिता, यथा रंगशीर्षः रंगपीठः नेपथ्यगृहं, यथा च प्रेक्षक निवेशः प्रतिपादितः, तथा यथा द्वाराणि कीर्तितानि, तथा नाट्यमण्डपं निर्माय तत्र संस्कृत नाट्यस्य अन्यस्य वा नाट्यस्य अभिनयः क्रियेत इति प्रयासः तथा न संजातः. यतोहि परमानेंट थिएटर बिल्डिंग तथा न निर्मापिता. टेम्पररी स्ट्रक्चर निर्माय तत्र मत्तवार्णीं स्थाप्य रंगशीर्षं रंगपीठं च कृत्वा द्विधा तत्र प्रयोगाः कृताः. तत्रापि संस्कृत नाटकस्य कृते साफल्यं, महत् साफल्यम् अवाप्तम् इति तु अस्माभिः प्रत्यक्षं दृष्टं. यदि मत्तवार्णी द्वय निर्माणेन कथं संस्कृत रूपकाणाम् अभिनये सौकर्यं जायते, विशेषश्च तत्र विजृम्भते इति एतानि यानि एते ये विशेषाः नाट्यमण्डपस्य भरतमुनिना कीर्तिताः, तदनुसारं स्थायी नाट्यमण्डपं निर्माय तत् प्रयोगः क्रियेत. संस्कृत नाटकानां वा स्यात्, वैदेशिक नाटकानां, भारतीय नाटकानां वा स्यात् इति एका संभावना. आंगिकस्य ये नाना विधयः भरतमुनिना प्रतिपादिताः, तेषु कः ग्राह्यः. 64 हस्तेषु सर्वे
ग्राह्याः न भवन्ति प्रयोग विशेषे, किन्तु तेषाम् उपादेयता तु वर्तते। इदानीं नाना प्रसंगाः ये अस्माभिः अस्माकं जीवनस्य क्रियते। मया विचारितं यत् एटीएम मध्ये गत्वा एटीएम कार्ड तत्र इंसर्ट कृत्वा अहं द्रव्यं निस्सारयामि, तत्र कः हस्तः तस्य अभिनये स्यात्, मुष्टिहस्तो वा स्यात्, अन्यथा वा कश्चन सर्पदंश हस्तो वा स्यात् इति विचारः कर्तुं शक्यते। किन्तु तथा यदि ज्ञात्वा अभिनयः क्रियते तत्र कश्चन विशेषः अवश्यं स्यात्, यतोहि हस्ताभिनयः यदा क्रियते तदा विशेषः भवति। अविज्ञाय यदा अभिनयः क्रियते तदानीमपि सम्यक् कर्तुं शक्यते इति न संशयः। ये दक्षा नाट्य प्रयोक्तारः सन्ति ते तु कुर्वन्ति एव, किन्तु सिद्धान्तं ज्ञात्वा कोटिं भरतमुनि प्रतिपादितां ज्ञात्वा विशेषः तत्र आपादयितुं शक्यते। एते आङ्गिकविशेषाः सन्ति, तेषाम् उपयोगः कथं करणीयः इति संभावना वर्तते। रीता गांगुली महोदया वर्तते, एनएसडी मध्ये कार्यं कुर्वाणा आचार्या वर्तते नाट्यस्य। तेन ये प्रयोगाः कारिताः तत्र आङ्गिकाभिनयस्य ये विशेषाः नाट्यशास्त्र प्रतिपादिताः ते बहुशः तत्र विन्यासं नीताः। प्रायशः सर्वे हस्ताः अभिज्ञान शाकुन्तलस्य यः प्रयोगः तया कारितः, प्रतिक्षणं कंचन हस्तं निर्माय अभिनेता तत्र अभिनयं करोति। क्वचित् क्वचित् तेन एकरसतापि जायते, तत्र मोनोटोनी जायते, किन्तु प्रयोगः कर्तुं शक्यते यत् एतेषाम् उपादेयता कीदृशी वर्तते इति एका संभावना वर्तते। अपरा या महती संभावना वर्तते यत् नाट्यशास्त्रे यह जीवनबोधः वर्तते, यद् विजन् वर्तते भरतमुनेः, तस्य साकारीकरणं, तस्य अवतारः अस्माकम् आधुनिक रंगमञ्चे भवतु इति अस्माभिः विचारणीयः। बहवः नाट्यनिर्देशकाः, महान्तः नाट्यनिर्देशकाः प्रयोगान् कुर्वन्ति। तेषां प्रयोगेषु एताः तिस्रोऽपि दिशा उन्मीलन्ति। गोवर्धन पांचाल महोदयः वर्तते, महान् नाट्यनिर्देशकः वर्तते अस्माकं समयस्य। तेन he laid a great emphasis on recreating the whole theater building of Bharat Muni's Natya Mandapa, and all the performances he directed after his retirement from NSD, be it Duta Vakyam, Prabuddha Rohineya and other Sanskrit plays. He directed Sanskrit plays in original language itself, and all the plays he directed, there he insisted that the whole theater of Bharat Muni will be, the physical structure will be created, and they were success, great success. इयम् एका संभावना वर्तते। अत्र विजया मेहता वर्यायाः प्रयोगः कारितः, तत्रापि मुद्राराक्षस प्रयोगे, शाकुन्तल प्रयोगे तया मत्तवाणी द्वयं रंगशीर्ष रंगपीठ स्वरूपं तया तथैव निर्मापितं, स्तंभाः तया तथैव निर्मापिताः। ते प्रयोगाः अत्यन्तमेव रमणीयाः अभवन्। मराठी भाषानुवादाः तया प्रयोजिताः, किन्तु नाट्यशास्त्रं तत्र उन्मीलति इति अनुभवितुं शक्यते स्म इति एका दिग् वर्तते। अभिनयस्य ये विधयः भरतमुनिना प्रतिपादितः, नाट्यायितं वाक्याभिनयः, पाठ्यांगानि पाठ्यभेदः कथम् अभिनयः इति आंगिकवाचिक सात्विक अभिनयानां ये विधयः तेन प्रतिपादिताः, तेषाम् अभ्यासः कथं करणीयः इति अपरा दिक्। अन्या च या तृतीया दिक् वर्तते, परां कोटिम् अधिरोहन्ति या दिक् वर्तते, नाट्यशास्त्रस्य जीवनमूल्यानि, रसस्य वैलक्षण्यं, या च दृष्टि भरतमुनेः वर्तते, पुरुषार्थबोधस्य तत्र संक्रान्तिः कथं भवेत् इति या दृष्टिर्वर्तते, सा अस्माकम् आधुनिकेषु प्रयोगेषु कथं परिलक्ष्येत इति धिया केचन नाट्यनिर्देशकाः प्रयोगं कुर्वन्ति। विशिष्य कावलं नारायण पणिक्कर महोदयस्य ये प्रयोगाः, स तु फिजिकल स्ट्रक्चर या वर्तते, भौतिकं यद् नाट्यमण्डपस्य स्वरूपं वर्तते तत् सर्वथा तादृशं भवतु इति तस्य आग्रहः क्वचिदपि नास्ति। आङ्गिकविधयोऽपि मम नाट्येषु तथैव प्रतिफलन्तु इत्यपि तस्य आग्रहः तथा नास्ति, किन्तु या अनुभूतिः वर्तते, संस्कृतनाटकं कालिदासस्य वा भवेत्, भासस्य वा भवेत्, तस्य अवगाहनं कृत्वा ततः सबटेक्स्ट् निस्सार्य तस्य अनुभूतिः कथं कारयितुं मया शक्यते, येन पुरुषार्थे परिणतिर्जायेत इति काचन तस्य दृष्टिर्वर्तते इति तिस्रः दृष्टयः उन्मीलन्ति इदानीं नाट्यशास्त्रस्य आधुनिकरङ्गमञ्चे संभावनायाः। एताः सर्वाः दृष्टयः इदानीं सार्थकतां गच्छन्ति इति सन्तोषस्य कश्चन विषयः वर्तते। एतावदेव उक्त्वा विरमामि। कालातिपातः जायते, महान् कालः मया गृहीतः, तस्य कृते अहं मर्षणीयः। धन्यवादाः। नमो नमः।